वयं गतसप्ताहे गतवर्गे सप्तमश्लोकतः एकादशश्लोकपर्यन्तं वयं पठितवन्तः। किन्तु तस्मिन् समये वयम् उक्तवन्तः तस्य शाङ्करभाष्यविषये वयम् अग्रिमवर्गे पश्यामः इति। तद् एकवारं तस्य शाङ्करभाष्यं दृष्ट्वा तदनन्तरं वयं 12 श्लोकं पठामः। सप्तमः श्लोकः अस्ति अमानित्वमदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः। एतस्य सामान्य अर्थकथनम् अभवत्, तदापि शाङ्करभाष्ये किं वदति इति केवलं पश्यामः। अमानित्वम् इत्यस्य अर्थः तत्र दत्तः अस्ति मानिनो भावो मानित्वम् आत्मनः श्लाघनं तद् अभावः अमानित्वम् इति भाष्ये भगवत्पादैः उक्तमस्ति। अनन्तरं मानिनो भावः मानिनो भावो मानित्वम् अहं योग्यः इति भावः तदेव मानित्वम् इति वदामः। स्वस्य गुणविषये श्लाघनं करोति, तद् स्वयमेव अहं मानी अस्ति इति भावः, अहं योग्यः अस्मि इति स्वयं चिन्तयति, तदेव मानित्वं। तद् नास्ति, तदेव अमानित्वं। स्वयं स्वस्य विषये अहं मानी अस्मि इति विचारः नास्ति चेत् किं वदति? अमानित्वम् इति वदति। द्वितीयं पदमस्ति तत्र अदम्भित्वम्, स्वधर्मप्रकटीकरणं दम्भित्वं तदभावः अदम्भित्वम्। इत्युक्ते स्वधर्मनिर्वहणं यदस्ति तद् आर्भाडेन आडम्बरेण सः प्रदर्शयति, तदेव दम्भम् इति वदति। तादृशप्रकटनं न करोति, तत् किमस्ति? अदम्भित्वम्। अमानित्वं किम् इति वयम् अवगतवन्तः, अदम्भित्वं किम् इति अवगतवन्तः। अनन्तरम् अहिंसा, अहिंसनं प्राणिनाम् अपीडनम् इति अस्ति। पीडां न करोति, सः भावः एव अहिंसा। अनन्तरं क्षान्तिः, इत्युक्ते प्राणिनां पीडनं न करोति, तदेव अहिंसा इति उक्तं किल। अत्र अन्ये स्वस्य उपरि अपराधं करोति चेदपि क्षमया तस्य व्यवहारः भवति। तादृश स्वभावः एव क्षोभः न भवति, तदेव क्षान्ति इति वदति। इत्युक्ते साक्षात् आगच्छतु, इत्युक्ते ऋजुरूपेण आगच्छतु, ऋजुरूपेण गच्छतु। स्वभावे तस्य स्वभावे कथं भवति? एक ऋजुता भवति, कुटिलता न भवति, तदेव क्षान्तिः इति वदति। कापट्यं न भवति, निष्कपटभावः, तदेव किं भवति? अविक्रिय अहिंसा
അഹിംസനം പ്രാണിനാം അപീഡനം ക്ഷാന്തിഃ പരാപരാധപ്രാപ്തൗ അവിക്രിയ. ഇല്ല, അന്യേ തസ്യ ഉപരി ദോഷം കുർവന്തി ചേതപി തേഷാമുപരി തസ്യ പ്രതിക്രിയ ന ഭവതി. ആർജവം ഇത്യുക്തെ തദേവ ഋജു ഭാവഃ. അവക്രത്വം വക്രരൂപേണ സ്വഭാവः न भवति तदेव आर्जवम्. इदानीं किम् अभवत् तत्र? अमानित्वम्, अदम्भित्वम्, अहिंसा, क्षान्तिः, आर्जवम्. अमानित्वमदम्भित्वम् अहिंसा क्षान्तिरार्जवम्. अनन्तरम् आचार्योपासनं शौचम् स्थैर्यमात्मविनिग्रहः. आचार्य उपासनम इत्युक्ते आचार्योपासनम मोक्ष साधनोपदेष्टुः आचार्यस्य शुश्रूषादि प्रयोगेण सेवनम्. आचार्यस्य सेवां करोति. किमर्थं करोति? यः आचार्यः मोक्षमार्गस्य उपदेशं करोति तादृश आचार्यस्य शुश्रूषादि सेवाकार्यम् एव आचार्योपासनम् इति वदति. मोक्षं प्राप्तुं भिन्न भिन्न मार्गाः सन्ति. तत्र गुरुसेवा, आचार्यसेवा तदेव आचार्योपासनम् इति वदति. अनन्तरं शौचम् इत्युक्ते किं? कायमलानां मृज्जलाभ्यां प्रक्षालनम्. मृत्, जलम् इत्यादि उपयुज्य शरीरमालिन्यस्य प्रक्षालनम्. तत् केवलं न. अनन्तरम् अन्तः च मनसः प्रतिपक्षभावनया रागादिमलानाम् अपनयनं शौचम्. शौचम् इत्युक्ते भाष्ये भगवत्पादैः किम् उक्तमस्ति? कायमलानां मृद्जलाभ्यां प्रक्षालनम्, अन्तः च मनसः प्रतिपक्षभावनया रागादिमलानाम् अपनयनं शौचम्. शौचम् इत्युक्ते बाह्यमालिन्यस्य निष्कासनं. कथं? मृत्, जलम् इत्यादि उपयुज्य बाह्यमलानां निष्कासनम्. अनन्तरम् अन्तः मनसि कीदृश मालिन्यं भवति? रागद्वेषादि मालिन्यं भवति. तेषां तादृशदोषाणां विचिन्तनं कृत्वा दूरीकुर्मः. तदपि शौचम् एव. अन्तः विद्यमानमालिन्यम् इत्युक्ते मनसः मालिन्यं, शरीरस्य मालिन्यं च, द्वयोः अपि निष्कासनम् एव शौचम्. अनन्तरम् एकमपि तत्र उक्तमस्ति, स्थैर्यम् इत्युक्ते किम्? स्थिरभावो मोक्षमार्गे एव, तदेव स्थैर्यम् इति वदति. कृताध्यवसायत्वम्, आत्मविनिग्रहः, आत्मनः अपकारस्य आत्मशब्दवाच्यस्य कार्यकारण संघातस्य विनिग्रहः, स्वभावेन सर्वतः प्रवृत्तस्य सन्मार्गे एव निरोधः, आत्मविनिग्रहः इति वदति. एतावन्ति कार्याणि मोक्षमार्गे एव निरन्तरं तस्य प्रवृत्तिः, तदेव स्थैर्यम्. अन्यत्र कुत्रापि व्यतिचलनं न भवति. सर्वदापि मोक्षमार्गे एव सः गच्छन् भवति.
तदेव स्थिरभावः तदेव स्थैर्यम् इति वदति स्वस्येव स्वदेहेन्द्रियादि संघाते तदेव आत्मनिग्रहः तद आत्मपदम् उपयुज्य तदेव चिन्तयति स्वप्रकृतं यदस्ति सर्वत्र स्वप्रकृतं स्वाभाविकतया कथं भवति सर्वत्र अटति किल मनः ततः किं भवति आत्मनः द्रोहः भवति देहेन्द्रियादि ततः निवर्तनं कृत्वा साक्षात् मार्गेण अग्रे नयति तदेव आत्मविनिग्रहः सर्वाणि कार्याणि इदानीम् उक्तमस्ति तत्र किं किं श्लोके उक्तमस्ति अमानित्वमदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः अमानित्वम् अनन्तरं मानिनो भावो मानित्वम् आत्मनः श्लाघनं तदभावः अमानित्वम् अदम्भित्वम् स्वधर्म प्रकटीकरणं दम्भित्वम् तदभावः अदम्भित्वम् अहिंसा अहिंसनं प्राणिनाम् अपीडनं क्षान्तिः परापराधप्राप्तौ अविक्रिया आर्जवः ऋजुभावः अवक्रत्वम् अनन्तरम् आचार्योपासनं मोक्षसाधनोपदेष्टुः आचार्यस्य शुश्रूषादिप्रयोगेण सेवनम् शौचं कायमलानां मृज्जलाभ्यां प्रक्षालनम् अन्तः च मनसः प्रतिपक्षभावनया रागादिमलानाम् अपनयनं शौचं स्थैर्यं स्थिरभावो मोक्षमार्गे एव कृताध्यवसायत्वम् अनन्तरम् आत्मविनिग्रहः आत्मनः अपकारकस्य आत्मशब्दवाच्यस्य कार्यकारणसंघातस्य विनिग्रहः स्वभावेन सर्वतः प्रवृत्तस्य सन्मार्गे एव निरोधः आत्मविनिग्रहः प्रत्येकं पदमपि स्वीकृत्य भाष्ये भगवत्पादैः तस्य व्याख्यानं कृतमस्ति अन्यरीत्या तस्य अध्ययनं वयं पूर्वमेव कृतवन्तः इदानीम् अष्टमश्लोकस्य शाङ्करभाष्यविषये पश्यामः इन्द्रियार्थेषु वैराग्य मन अहंकार एव च जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् न दृश्यते महोदय श्लोकः अत्र गत सप्ताहे मया स्थापितः किल स्लैड् न दृश्यते स्लैड् अत्र नास्ति इदानीं केवलं शाङ्करभाष्यमेव वदन्नस्मि अस्तु श्लोकः वयं गतसप्ताहे श्लोकं वयं पठितवन्तः तस्मात् केवलं भाष्यमेव अत्र इदानीं वदन्नस्मि चिन्ता नास्ति खलु सप्तमश्लोकमपि वा सप्तमश्लोकमपि वा सप्तमश्लोकं सप्तमश्लोकतः आरभ्य शाङ्करभाष्यमेव वदन्नस्ति इत्युक्ते गतसप्ताहे मया सप्तम आरभ्य एकादशपर्यन्तं पाठितं किन्तु शाङ्करभाष्यविषये वयम् अग्रिमसप्ताहे वदामः इति उक्तवन्तः आसन् तदनुसृत्य केवलं शाङ्करभाष्यमेव इदानीं पश्यामि तदनन्तरं त्रयोदशतः अहं श्लोकं प्रकटयामि अत्र एतान् श्लोकान् वयं पूर्वं दृष्टवन्तः एव
पदच्छेद अर्थ विवरणं सर्वं तत्र दर्शितवन्तः। भवन्तः गतवर्गं पश्यन्ति चेत् तत्र द्रष्टुमपि शक्यते। इदानीम् अष्टमश्लोकस्य शाङ्करभाष्यमस्ति। इन्द्रियार्थेषु शब्दादिषु दृष्टादृष्टेषु विषयभोगेषु विरागभावो वैराग्यम्। पश्यतु, इन्द्रियार्थेषु वैराग्य मनहङ्कार एव च जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् इति आसीत् श्लोकः। इन्द्रियार्थेषु शब्दादिषु, इन्द्रियार्थेषु इत्युक्ते कः अर्थः? शब्दादिषु, शब्दस्पर्शरूपरसगन्धादिषु इत्यर्थः। दृष्टादृष्टेषु विषयभोगेषु विरागभावो, तत्र विरागभावः भवति चेत् तस्य नाम एव वैराग्यम्। अनहङ्कारम्, अनहङ्कारः अहङ्कारभावः एव च। शब्द स्पर्श रूप रस गन्धादिषु पूर्वं वयम् अनुभूतवन्तः भवति किल, अथवा तद् विहाय अपि मनसि अस्माकम् अन्तरङ्गे भोगविषयेषु आसक्तिः भवति। तादृश आसक्तिः न भवति, तादृशभावः एव वैराग्यः। अहङ्कारस्य अभावः अनहङ्कारः। पदद्वयमपि अवगतम् इति चिन्तयामि। अनन्तरं जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम्। जन्म च मृत्युः च जरा च व्याधयः च, एतत् सर्वं मिलति चेत् दुःखानि च तेषु जन्मादि दुःखान्तेषु प्रत्येकं दोषानुदर्शनम्। जननं तदेव जन्म, मरणं किल, जन्म मृत्यु, अनन्तरं जरा वार्धक्य रोगाः, अनन्तरं दुःखम् इत्यादिषु, इत्युक्ते जननतः दुःखपर्यन्तं यदि यदुक्तं तत्र सर्वत्र दोषं दृष्ट्वा दोषदर्शनं तत्र सर्वत्र तद् निरन्तरं तादृशकार्येषु दोषदर्शनं कृत्वा ततः दूरे गमनं, तदेव जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम्। तदेव भगवत्पादैः उक्तमस्ति। पुनः अपि तस्य व्याख्यानं करोति। सामान्यं किमस्ति? जन्म मृत्यु जरा व्याधि दुःखदोषानुदर्शनम् इत्युक्ते जन्म मृत्यु जरा व्याधयः दुःखानि, तेषु जन्मादि दुःखान्तेषु प्रत्येकं दोषानुदर्शनम्, एकैकत्रापि दोषदर्शनम्। अनन्तरं वदति जन्मनि गर्भवास योनिद्वारा निस्सरणं दोषः। एकैकत्र कथं दोषः भवति इति पुनः भाष्ये वदति। जन्मनि, जन्म विषये दोषः कुत्र? गर्भवास योनिद्वारा निस्सरणं, तदेव तत्रत्य दोषः किल। मातुः गर्भे यदा वयं भवामः तत्र कियत् कष्टकरमस्ति इति चिन्तनीयम्। तस्य अन्तः जननात् पूर्वं गर्भपात्रे यः वासः अस्ति सः वासः कीदृश दुःखकरम् अस्ति इति 10 मासपर्यन्तं तत्र यदा मासत्रयम् अथवा मासचतुष्टयं यदा भवति तदा बोधः भवति इति वदति। तदा आरभ्य सर्वमपि वयम् अवगच्छामः इति वदन्ति। तादृश
अनुभवः तत्र भूत्वा तत् कष्टं सर्वम् अनुभोक्तव्यं किल जले तदपि तत्र बहिः किमपि द्रष्टुं न शक्यते एकलघुस्थाने तत्रापि शीर्षासनं कृतम् इव तत्रत्य स्थितिः सर्वं भवन्तः जानन्ति तत्र कियत् कष्टकरं भवति तत्र बन्धनं कृत्वा अस्मान् स्थापयन्ति नाभितः तत्र बन्धनं कृत्वा तत्र भवन्ति खलु तत्रत्य वासः तत्र विद्यमानकष्टम् अनन्तरं बहिरागमनम् एक लघु द्वारेण इत्युक्ते योनिनाळतः बहिरागमनं कियत् कष्टकरं भवति ततः निर्गमनं कियत् कष्टकरं भवति तादृशदोषाणां विचारः मनसि तद् निरन्तरं चिन्तयामः चेत् पुनः तत्र अस्माकम् इच्छा न भवति तदनन्तरं मरणं जनन मरणादिषु किल मरणं किं तत्रत्य दोषः कथं कष्टेन मरणं प्राप्नुमः तत् निरन्तरं चिन्तयामः केवलं तद् न तादृशमेव वार्धक्यं यदा वार्धक्यं भवति तदानीं कीदृश दुःखपूर्णजीवनं भवति इति अस्माकं स्मरणशक्तिः गच्छति तेजः गच्छति अन्येषां निन्दनं सर्वदा श्रोतव्यं भवति एतादृश दोषाणां दर्शनं तत्र अनन्तरम् अस्माकं मस्तकम् अस्माकम् अन्य अवयवेषु मर्मप्रधानस्थानेषु कीदृशदोषाः भवन्ति अनन्तरम् आध्यात्मिकम् आदिभौतिकम् आदिदैविकम् इत्यादि त्रिविध दोषकारणैः निरन्तरं चिन्तयामः एतत् सर्वमेव जन्म मृत्यु जराव्याधि दुःखदोषानुदर्शनम् इत्यस्य भाष्यस्य अर्थः तस्य भाष्यं कं भवति जन्मनि गर्भवास योनिद्वारा निस्सरणं दोषः तस्य अनुदर्शनम् आलोचनम् तथा मृत्यो दोषानुदर्शनम् तथा जरायां प्रज्ञाशक्ति तेजो निरोध दोषानुदर्शनम् परिभूतता च इति तथा व्याधिषु शिरोरोगादिषु दोषानुदर्शनम् तथा दुःखेषु भूतादैव निमित्तेषु इत्युक्ते त्रिविध दुःखम् आध्यात्मिकम् आदिभौतिकम् आदिदैविकम् तत्र सर्वत्र निरन्तर विचारः अनन्तरमपि भाष्यमस्ति दुःखानि एव दोषाः दुःखदोषः तस्य जन्मादिषु पूर्ववत् अनुदर्शनम् दुःखं जन्म दुःखं मृत्युः दुःखं जरा दुःखं व्याधयः दुःख निमित्तत्वात् जन्मादयः दुःखानि इति वदन्ति न पुनः स्वरूपेण एव दुःखम् इति एतादृश दुःखानि सन्ति किल ततः एव दुःखदोषः ततः एव जन्म एव दुःखम् इति वयम् अवगच्छामः तादृशरीत्या अस्माभिः दुःखस्य अवगमनं भवेत् इत्युक्ते जननं दुःखं मरणं दुःखम् अनन्तरं जरा मध्ये विद्यमानावस्थासु जरा अवस्था दुःखं व्याधिः दुःखम् अनन्तरम् एतत् सर्वमेव अपि दुःखमस्ति तदेव जननतः आरभ्य मरणपर्यन्तं सर्वमपि दुःखकारणम्
तस्मात् एतत् सर्वमपि दुःखम् इति कारणेन स्वरूपेण एव दुःखं नास्ति इति कारणम्। जननम् एकं कारणं, मरणम् एकं कारणं, व्याधि एकं कारणं, तत्र त्रिविध आध्यात्मिक, आदिभौतिक, आदिदैविक दुःखकारणानि, तेन एव दुःखं भवति। इतोपि व्याख्यानं करोति, एवं जन्मादिषु दुःखदोषानुदर्शनात् देहेन्द्रिय विषय भोगेषु वैराग्यम् उपजायते, ततः प्रत्यगात्मनि प्रवृत्तिः करणानाम् आत्मदर्शनाय एवं ज्ञानहेतुत्वात् ज्ञानम् उच्यते जन्मादि दुःखदोषानुदर्शनम् इति वदति। एवं जननतः जननम् आरभ्य निरन्तरं दुःखदोषम् अस्माभिः, दुःखदोषदर्शनम् अस्माभिः चिन्तनीयम्। इत्युक्ते देहम्, इन्द्रियः, अनन्तरं देहः, इन्द्रियः, इन्द्रियविषयभोगाः इत्यादि कार्येषु वैराग्यस्य उद्भवः भवेत्। तस्मात् अंतःकरण वस्तूनां प्रवृत्तिः सर्वम् आत्मदर्शनार्थम् अन्तर्मुखत्वेन आत्मदर्शनं प्रति नेतव्यम्। एतादृशरीत्या जन्मतः आरभ्य दुःखदोषानुदर्शनं ज्ञान निमित्तं कारणं भवति। तदपि ज्ञानम् इति वदति। इत्युक्ते एवं जन्मादिषु दुःखदोषानुदर्शनात् देहेन्द्रिय विषयभोगेषु वैराग्यम् उपजायते, ततः प्रत्यगात्मनि प्रवृत्तिः करणानाम् आत्मदर्शनाय एवं ज्ञानहेतुत्वात् ज्ञानम् उच्यते जन्मादि दुःखदोषानुदर्शनम् इति पदेन एवं व्याख्यानं कृतवन्तः। अग्रिमः नवमः श्लोकः। असक्तिरनभिष्वङ्ग पुत्रदारागृहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टो भवत्तिषु। तत्र असक्तिः इति पदमस्ति। सक्तिः संग निमित्तेषु विषयेषु प्रीति, तस्य नाम एव सक्ति। संग निमित्तेषु विषयेषु प्रीति, तद् अभावः असक्तिः। तस्य अर्थः कः? संग विषयेषु आसक्तिः न भवेत्, तदेव असक्तिः। केन कारणेन तत्र अस्माकं प्रीतिः भवति? संसर्गेण वस्तूनाम् उपरि प्रियं भविष्यति, तस्य अभावः एव असक्तिः। वस्तूनाम् उपरि अस्माकं प्रीतिः न भवेत्। प्रीतिः भवति चेत् किं भवति? तत्र आग्रहः भवति, इच्छा भवति, तद् आवश्यकम् इति भवति, तदेव असक्तिः। तत्र सक्तिः भवति चेत् अस्माकं मोक्षविघातः भवति। तस्मात् तत्र असक्तिः भवेत्। संसर्गेण वस्तूनाम् उपरि कीदृश इच्छा भवति, तादृश इच्छायाः निवारणम्, तस्य अभावः एव असक्तिः। अनभिषङ्गः, असक्तिरनभिषङ्गः इति अस्ति किल। अनभिषङ्गः, अभिषङ्गाभावः। अभिषङ्गः नाम सक्तिविशेषः एव अनन्यात्म भावनालक्षणः। यथा अन्यस्मिन् सुखनि दुःखनि वा अहम् एव सुखी दुःखी च, जीवति मृदेव अहम् एव जीवामि
मरिष्यामि च इति भावः इत्युक्ते यत् शरीरमस्ति ततः अन्यः एव अहमस्मि इति भावः नास्ति अनभिषङ्गम् इत्युक्ते अन्यः सुखी अस्ति दुःखी अस्ति तेन कारणेन अहमपि सुखी दुःखी इत्यादि चिन्तयामि अन्ये जीवनं कुर्वन्ति इति कारणेन अहमपि जीवनं करोमि इति चिन्तयति अन्ये यदा मरणं प्राप्नुवन्ति तेन कारणेन ममापि मरणमस्ति इति चिन्तयति तत्र मम अपि एतत् सर्वं नास्ति इति भावः तदेव अनभिषङ्गः किले तत्र अन्यस्य एतत् सर्वं दृष्ट्वा मम अपि तादृश मरणादि कार्याणि भवति इति चिन्तनं नास्ति चेत् सः अनभिषङ्गः अनन्तरं क्व इति आह पुत्रधारा गृहादिषु पुत्रेषु दारेषु गृहेषु आदि ग्रहणाद् अन्येषु अपि अत्यन्ते इष्टेषु दासवर्गादिषु उच्च उभयं ज्ञानार्थत्वाद् ज्ञानम् उच्यते अप कस्य विषये तद् अनभिषङ्गः इति वदति पुत्राः अनन्तरं पत्न्यः दाराः गृहाणि एतादृशविषयेषु अन्यवस्तुषु अपि प्रियकारणेन सेविकादिषु सर्वत्रापि आसक्तिः अनभिषङ्गः ज्ञानप्राप्ति उपाय एव तस्मात् तदपि ज्ञानम् इति वक्तुं शक्नुमः तत्र सर्वत्रापि किं भवति इच्छा नास्ति अनभिषङ्गः भवति तत्र अन्यत्र वस्तुषु आसक्तिः भवति चेत् आसक्तिः भवति पुत्रदारा गृहादि वस्तुषु अनभिषक्तः भवति चेत् किं भवति तदपि मोक्षकारणमेव ज्ञानप्राप्तिनिमित्तं तदपि कारणं भवति अनन्तरं नित्यं च समचित्तत्वं तुल्यचित्तता समचित्तत्वम् इत्युक्ते किं नित्यं च इति समचित्तत्वम् इष्टानिष्टोपपत्तिषु इति उक्तमस्ति किल तत्र नित्यं च समचित्तत्वं तुल्यचित्तता सर्वत्र तुल्यचित्तता एव समचित्तत्वम् इष्ट अनिष्टोपपत्तिषु इत्युक्ते कः अर्थः इष्टानाम् अनिष्टानां च उपपत्तयः सम्प्राप्तयः तासु इष्टानिष्टोपपत्तिषु नित्यम् एव तुल्यचित्तता एकवस्तु इष्टवस्तु भवतु अथवा अनिष्टवस्तु भवतु तत्र सर्वत्र तुल्यरूपेण चिन्तनम् इष्टोपपत्तिषु न हृष्यति अधिकम् अहम् इच्छामि इति कारणेन तत्र आनन्दः तत्र हृष्यति इति नास्ति अथवा न इच्छामि इति कारणेन न कुप्यति अनिष्टोपपत्तिषु न कुप्यति किल तत् च एतत् नित्यं समचित्तत्वं ज्ञानं तदपि समचित्तत्वं तदपि ज्ञानम् इति वदति तदपि ज्ञान हेतुः भवति तदपि ज्ञानमेव इति वदति सर्वदा समचित्तत्वं भवितव्यं तुल्यताभावः भवेत् इष्ट अनिष्ट वस्तुषु यद् प्राप्नोति चेत् इष्टवस्तुषु प्राप्ति भवति चेदपि न हृष्यति अनिष्टवस्तुः भवति चेदपि दुःखं न अनुभवति वस्तुषु तुल्यभावः भवति तस्य
यद् इष्टवस्तूनि सन्ति तस्य आगमने सन्तोषानुभवः वा अनिष्टवस्तूनाम् आगमने कोपः वा न भवति। तदेव समचित्तता, तदपि ज्ञानम् एव इति वदति। समचित्तता अपि ज्ञानमेव। अनन्तरं दशमश्लोकः। मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेविक्तुम् अरतिर्जनसंसदिः। तस्य भाष्यं साक्षात् भाष्यमेव पश्यन्तः स्मः। पूर्वं वयं पठितवन्तः इति कारणेन 11 श्लोकपर्यन्तं वयं पठितवन्तः, तस्मादेव भाष्यं साक्षात् पश्यामः। मयि च ईश्वरे अनन्ययोगेन अपृथक् समाधिना न अन्यो भवतो वासुदेवात् परः अस्ति, अतः स एव नो गतिः इति एवं निश्चिता अव्यभिचारिणी बुद्धि अनन्ययोगः तेन भजनं भक्तिः न व्यभिचरणशीला अव्यभिचारिणी सा च ज्ञानं तदपि ज्ञानम् इति वदति। किम्? ईश्वरः, अहम् ईश्वरः एव, अहम् ईश्वरः इति कारणेन मत्तः एकाग्रबुद्ध्या मत्तः व्यतिचलनं न भवति। भगवतः वासुदेवस्य अपेक्षया अन्यत् किमपि श्रेष्ठं नास्ति इति भावः। तस्मात् तस्मिन्नेव सदा सर्वदा चिन्तनं, तत्रैव शरणं प्राप्नुमः। दृढनिश्चयः तादृश, व्यतिचलनं नास्ति ततः, तादृशी बुद्धिः भजनं भक्तिः तदपि ज्ञानमेव। तादृशी भक्तिः भवति चेत् तदपि ज्ञानमेव। विविक्तदेशसेवित्वं, विविक्त स्वभावतः संस्कारेण वा अशुच्यादिभिः सर्वव्याघ्रादिभिः न सर्पव्याघ्रादिभिः च रहितः अरण्य नदी पुलिन देवगृहादिभिः विविक्तो देशः तं सेवितुं शीलम् अस्य इति विविक्तदेश सेवी तस्य भावः विविक्तदेशसेवित्वं। विविक्तेषु हि देशेषु चित्तं प्रसीदति, यतः ततः आत्मादिभावना विविक्ते उपजायते, अतो विविक्तदेशसेवित्वं ज्ञानं। विविक्तदेशसेवित्वमपि ज्ञानम् इति वदति। कारणं किम्? विविक्तदेशेषु वासं करोति, तदेव विविक्तदेशसेवित्वं। स्वाभाविकतया अथवा मनुष्य संस्कारेण वा अशुचि सर्पः अनन्तरं दुष्टमृगादिभिः ततः सर्वदा स्थानतः मुक्तः वनप्रदेशः अथवा नदीतीरम् इत्युक्ते नदी मध्ये यत्र मृत् भवति तादृशस्थानम् अथवा देवालयादि स्थानेषु एकान्तप्रदेशेषु वासं कर्तुं यः शीलः अस्ति तदेव विविक्तदेशवासित्वम् इति वदति। तत्र यदा वासं करोति, एकान्तप्रदेशेषु यदा वासं कुर्मः, मनः शान्तं भवति तत्र। तेन कारणेन आत्मचिन्तनस्य एकान्तता तत्र संभवति, तदेव विविक्तदेशसेवित्वम् इति वदति। तदपि ज्ञानकारणम् एव इति अत्र वदति। अनन्तरम् अरतिः, अरमणं जनसंसदि, जनानां प्रकृतानां
ജനാനാം അഥവാ പ്രാകൃതാനാം സംസ്കാരശൂന്യാനാം അവിനീതാനാം സംസദ് സമവായോ ജനസംസദ് ന സംസ്കാരവതാം വിനീതാനാം സംസദ് തസ്യാഹ ജ്ഞാനോപകാരിത്വാത് അതഃ പ്രാകൃതജനസംസദി അരതിഹി. പ്രാകൃതജനസംസദി അരതിഹി ജ്ഞാനാർത്ഥത്വാത് തദപി ജ്ഞാനം ഇതി വദന്തി. കിം ഇതി ഉക്തവന്തഃ? സംസ്കാരശൂന്യജനാഃ വിനയഃ നാസ്തി താദൃശജനാഃ പ്രാകൃതജനാഃ ഇതി വദന്തി. തൈഃ സഹ സംസർഗഃ ഏവ ജനസംസത് ഇതി വദതി. സംസ്കാരസമ്പന്നാഃ വിനീത സ്വഭാവയുക്താഃ വിനയ സ്വഭാവയുക്താഃ തൈഃ സഹ സംസർഗഃ ജ്ഞാനാർജന സഹായകരണമേവ തത് വർജ്യം നാസ്തി. കിം വർജ്യമസ്തി? സംസ്കാരശൂന്യ ജനാഃ വിനയഃ നാസ്തി താദൃശജനാഃ താദൃശ പ്രകൃത ജനാഃ സന്തി പ്രാകൃത ജനാഃ സന്തി. തൈഃ സഹ സമ്പർക്കഃ ന ഭവേത്. താദൃശ ജനൈഃ സഹ സംസ്കാരഃ നാസ്തി വിനയഃ നാസ്തി താദൃശ ജനൈഃ സഹ സമ്പർക്കഃ നാസ്തി ചേത് കിം ഭവതി? ജ്ഞാന പ്രാപ്തിഃ അഥവാ തത്ര ഇച്ഛ ന ഭവതി. പ്രാകൃത ജനസംസർഗാത് അരതി. ജനസംസർഗാത് ഇത്യുക്തെ ഉത്തമജനൈഃ സഹ സംസർഗഃ ന ഭവേത് ഇതി ന വദതി. ഇത്യവ ശങ്കരഭാഷ്ये ഭഗവത്പാദൈഃ ഉക്തമസ്തി. അസംസ്കൃത ജനൈഃ സഹ സമ്പർക്കഃ ന ഭവേത്. തസ്യ നാമ ഏവ അരതി. തത്ര ആസക്തിഃ നാസ്തി. ജ്ഞാനഹേതു തദപി ജ്ഞാന കാരണമേവ തദപി ജ്ഞാനം ഇത്യവ വയം വക്തും ശക്നുമഃ. ഇതോപി ഏകഃ ശ്ലോകः अस्ति. അധ്യാത്മജ്ഞാന നിത്യത്വം തത്വജ്ഞാനാർത്ഥദർശനം ഏതജ്ഞാനമിതി പ്രോക്തമജ്ഞാനം യതതോന്യഥാ. അധ്യാത്മജ്ഞാന നിത്യത്വം ആത്മാദിവിഷയം ജ്ഞാനം അധ്യാത്മജ്ഞാനം തത്ര നിത്യഭാവോ നിത്യത്വം. ആത്മാദിവിഷയജ്ഞാനേഷു നിത്യചിന്തനം ഇത്യർത്ഥഃ. ഇത്യുക്തെ ആത്മനഃ വിഷയെ സദാ സർവദാ ചിന്തനം. തസ്യ നാമേവ അധ്യാത്മജ്ഞാന നിത്യത്വം. തത്ര നിരന്തര ചിന്തനം നിഷ്ഠാപൂർണ ചിന്തനം തദേവ അധ്യാത്മജ്ഞാന നിത്യത്വം. അമാനിത്വാദിനാം ഇത്യുക്തെ കുതഹാരംഭം സപ്തമശ്ലോകതഃ ആരഭ്യ ദശമശ്ലോകപര്യന്തം ജ്ഞാനസാധനാനാം ഭാവന പരിപാകനിമിത്തം തത്വജ്ഞാനം. തസ്യ അർത്ഥോ മോക്ഷഃ സംസാരോ പരമഃ. തസ്യ ആലോചനം തത്വജ്ഞാനാർത്ഥദർശനം. തത്വജ്ഞാന ഫലാലോചനേഹി തത്സാധനാനുഷ്ഠാനേ പ്രവൃത്തിഃ സ്യാദിതി. ഇത്യുക്തെ സപ്തമ ശ്ലോകതഃ ആരഭ്യ അമാനിത്വം തതഃ ആരഭ്യ ജ്ഞാനപ്രാപ്തി ഉപായാൻ ഉക്തവന്തഃ. തത്ര സർവത്ര പക്വതാം പ്രാപ്യ തത്വജ്ഞാന വിഷയെ തസ്യ പരമഫലം സംസാരതഃ ഉപരതി. സംസാരതഃ ബഹിർഗമനം സംസാരലോകതഃ വിരാമഃ ഭവേത്. ഇത്യുക്തെ മോക്ഷഃ. തദേവ മോക്ഷം ഇതി പരിചിന്തനം ഏവ തത്വജ്ഞാനാർത്ഥദർശനം.
തത്വജ്ഞാനസ്യ ഫലം യദസ്തി തസ്മിൻ വിഷയേ ചിന്തനം അപി ജ്ഞാനാർജനമേവ. തദ് വിഷയേ യഥാ വയം സർവദാ ചിന്തയാമഃ തദർത്ഥം കിം കിം ആവശ്യകം തത്ര അസ്മാകം രതിഃ ഭവതി ഇത്യർത്ഥഃ. ഏതത് ശങ്കരഭാഷ്യമേവ ഏതത് സർവം. ഏതത് അമാനിത്വാദി തത്വജ്ഞാനാർത്ഥ ദർശനാന്തം ഉക്തം ജ്ഞാനം ഇതി പ്രോക്തം. ജ്ഞാനാർത്ഥത്വാത് അമാനിത്വം തതഃ ആരഭ്യ തത്വജ്ഞാനാർത്ഥ ദർശന പര്യന്തം യദ് യദ് ഉക്തം ഏതത് സർവമപി ജ്ഞാനമേവ ഇതി അവഗന്തവ്യം. കാരണം കിം ഏതത് സർവം കഥം ജ്ഞാനം ഭവതി? ജ്ഞാനാർത്ഥത്വാത് ജ്ഞാനം പ്രാപ്തും ഏതത് സർവം ആവശ്യകം ഇതി കാരണേന. അമാനിത്വതഃ ആരഭ്യ തത്വജ്ഞാന ദർശനം പര്യന്തം സപ്തമശ്ലോകതഃ ഏകാദശഃ ശ്ലോകഃ താവത് പര്യന്തം ജ്ഞാനലക്ഷണാനി ഉക്താനി. ജ്ഞാനം കിമിതി തത്ര ഉക്തം. കിമർത്ഥം ഏതത് സർവം ജ്ഞാനമിതി ഉക്തവന്തഃ? ജ്ഞാനപ്രാപ്തി നിമിത്തം ഏതത് സർവം ആവശ്യകം ഇതി കാരണേന. ഏതാനി കാര്യാണി കരണീയാനി ഇതി കാരണേന. അജ്ഞാനം യത് അതഃ അസ്മാത് യഥോക്താത് അന്യഥാ വിപര്യേണ മാനിത്വം ദംഭിത്വം ഹിംസ അക്ഷാന്തിഃ അനാർജവം ഇത്യാദി അജ്ഞാനം വിജ്ഞേയം പരിഹരണായ സംസാര പ്രവൃത്തി കാരണത്വാത് ഇതി. യദ്യത് ഉക്തം തതഃ തതഃ കിം കിം ആവശ്യകം അസ്മാകം? മാനിത്വം ദംഭിത്വം ഹിംസ അക്ഷാന്തിഃ അനാർജവം ഏതത് സർവം പരിഹാരയോഗ്യമേവ അജ്ഞാനം ഏവ ഇതി അസ്മാഭിः അവഗന്തവ്യം. ഏതത് സർവമപി അജ്ഞാനം ഇതി ജ്ഞാത്വാ ഏതത് സർവമേവ സംസാര നിമിത്തം കാരണരൂപേണ ഭവന്തി ഇതി ജ്ഞാത്വാ തതഃ ദൂരെ ഭവിതവ്യം. തതഃ ദൂരെ വയം ഭവാമഃ ചേത് ജ്ഞാനം ഭവതി. തസ്മാത് ഏതത് സർവം ജ്ഞാനകാരണം ഇതി ആചാര്യഃ വദതി. യഥോക്തേന ജ്ഞാനേന ജ്ഞാതവ്യം കിം ഇതി ആകാംക്ഷായാം ആഹ ജ്ഞേയം യത് തത് ഇത്യാദി. ഏതാദൃശ ജ്ഞാനേന കിം പ്രാപ്തവ്യം ഇതി പൃച്ഛതി ചേത് താദൃശ ആകാംക്ഷ ഭവതി ചേത് ജ്ഞേയം യത് തത് ഇതി ശ്ലോകേന അഗ്രിമശ്ലോകः 12തമശ്ലോകः अस्ति. ജ്ഞേയം യത് തത് പ്രവക്ഷ്യാമി. തതഃ ആരഭ്യ വയം പദച്ഛേദസഹിതം പശ്യാമः. തതഃ ആരഭ്യ കിമസ്തി ആകാംക്ഷായാം ആഹ ജ്ഞേയം യത് തത് ഇത്യാദി. ജ്ഞേയം ഇത്യാദി ശ്ലോകः ഇതി ആരംഭः ഭവതി. തതഃ ആരഭ്യ തസ്മിൻ വിഷയേ യഥോക്തേന ജ്ഞാനേന ജ്ഞാതവ്യം കിം ഇതി വദതി. അനന്തരം പശ്യതു. അനന്തരമപി കിഞ്ചിദപി ഭാഷ്യമസ്തി. നനു യമാഃ നിയമാഃ ച അമാനിത്വാദയഃ ന തൈഃ ജ്ഞേയം ജ്ഞായത്തെ. നഹി അമാനിത്വാദി കസ്യചിത് വസ്തുനഃ പരിച്ഛേദകം ദൃഷ്ടം. സർവത്ര ഏവ ച യത് വിഷയം ജ്ഞാനം തത് ഏവ തസ്യ ജ്ഞേയസ്യ പരിച്ഛേദകം ദൃശ്യത്തെ. നഹി അന്യവിഷയേണ ജ്ഞാനേന അന്യത് ഉപലഭ്യത്തെ യഥാ ഘടവിഷയേണ ജ്ഞാനേന അഗ്നിഃ ഇതി തസ്യ ഭാഷ്യം. ഇത്യുക്തെ കः അർത്ഥः? പൂർവപക്ഷി വദതി അമാനിത്വം ഇത്യാദി യമ നിയമാദയഃ ഏവ. ഏതത് യമനിയമാദി കാരണൈഃ ഏവ ജ്ഞാതവ്യമസ്തി. കിന്തു തതഃ ഏതത് സർവം അവഗന്തും ന ശക്നുമഃ. അമാനിത്വം ഇത്യാദി യദ് യദ് ഉക്തം തത് സർവം
तत्र निर्वचनरूपेण वयं द्रष्टुं न शक्नुमः। सर्वत्र किं ज्ञानार्थं विषयः भवति तदपि ज्ञानमित्येव अत्र वदति। इत्युक्ते एक ज्ञानं येन वयम् अवगच्छामः तेन अन्यविषये ज्ञानं न भवति इति कारणेन एतदपि ज्ञानम् इत्येव वदति। तस्य उदाहरणं वदति यद् अग्निम् अवगच्छति तेन ज्ञानेन अग्निकूटस्य अवगमनं न भवति खलु। यदा घटविषयेण ज्ञानेन अग्निः अग्निकूटस्य अवगमनेन अग्निविषये ज्ञानं न भवति। तदेव वदति न एषः दोषः ज्ञाननिमित्तत्वात् ज्ञानमुच्यते इति हि अवोचाम ज्ञानसहकारिकारणत्वात् च। तस्य उत्तरं वदति, तस्य समाधानं किं वदति? पूर्वपक्षी पृच्छति अग्नि उत्पादनं यद् करोति इत्युक्ते अग्निकूटं यदस्ति तेन तस्य ज्ञानेन अग्निज्ञानं न भवति किल। तादृशम् एतत् सर्वं ज्ञानस्य कारणं भवति इति कारणेन एतयोः अवगमनेन एतेषाम् अवगमनेन इत्युक्ते किम् अमानित्वं तः आरभ्य यद्यदस्ति तस्य अवगमनेन ज्ञानावगमनं न भवति खलु इति पूर्वपक्षी पृच्छति। तदानीं तस्य समाधानं किं भवति? एतादृशदोषः न भवति, एतत् सर्वमपि ज्ञानस्य कारणं भवति इति कारणेन ज्ञानेन सह एतत् सर्वं समान्तररूपेण तिष्ठति इति कारणेन तदपि ज्ञानमेव इति प्रकटीकरोति। कुतः प्रकटीकरोति इत्युक्ते अग्रिमश्लोकतः तादृशप्रकटनं करोति। इदानीं 7:00 जातमस्ति इति कारणेन वयम् अत्र अद्य शङ्करभाष्यम् एव दृष्ट्वा अद्यतनवर्गं वयं समापयामः। आहत्य एकवारं भवन्तः पश्यन्तु। 7मश्लोकतः 11 श्लोकपर्यन्तं यद्यद् शाङ्करभाष्यं दत्तमस्ति तत् सर्वम् उपयुज्य किम् उक्तम् इत्युक्ते ज्ञानकारणवस्तूनि कानि भवन्ति किल। अमानित्वम्, अदम्भित्वम्, अहिंसा, क्षान्ति, आचार्योपासनं, शौचं, स्थैर्यं, ततः आरभ्य एवं बहूनि कार्याणि उक्तवन्तः। एतत् सर्वं ज्ञानमेव भवति इति आचार्यः वदति। तदा पूर्वपक्षी पृच्छति, एवं चेत् एतत् सर्वं ज्ञानमेव इति कथं वक्तुं शक्नुमः? अग्नेः उत्पादनं करोति कूटं यदस्ति तद् अग्नेः उत्पादनं करोति, किन्तु तस्य विषये ज्ञानकारणेन अग्निज्ञानं न भवति खलु इति पृच्छति चेत् एवं न एतत् ज्ञानम्। एतानि वस्तूनि सर्वम् अथवा एते विषयाः सर्वविधविषयाः अपि अमानित्वम्, अदम्भित्वम्, यद्यदुक्तम् अहिंसा, क्षान्तिः, आर्जवम्, आचार्योपासनं, शौचम्, अनन्तरं यद्यदुक्तं तत् सर्वमपि ज्ञानमेव। तेन एव ज्ञानम् अपि भवति इति कारणेन एतत् ज्ञानम् इति अवगमने दोषः नास्ति। तस्य कारणानि अग्रिमश्लोके वदति। ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्तन्न सदुच्यते। तदारभ्य वयम् अग्रिमवर्गे वयं पठामः। किन्तु भ्रमः मास्तु। अद्य किमर्थं
एतद् स्लैड् न प्रदर्शितम् इत्युक्ते एतत् सर्वमपि सप्तमश्लोकतः 11 श्लोकपर्यन्तं गतसप्ताहे वयं पदच्छेदः, पदानुपदम् अर्थः, अनन्तरं सामान्य अर्थः, सर्वं तस्य तात्पर्यम्, एतत् सर्वम् अन्वयः, एतत् सर्वं वयं दृष्टवन्तः, पठितवन्तः, तत्र विवरणमपि कृतवन्तः। तस्मिन् सन्दर्भे शाङ्करभाष्यं द्रष्टुं समयः न भवतीति कारणेन तदानीं मया उक्तमासीत् अग्रिमसप्ताहे पश्यामः इति। तेन कारणेनैव इदानीं सप्तमश्लोकतः 11 श्लोकपर्यन्तं सम्पूर्णतया शाङ्करभाष्यमेव वयं दृष्टवन्तः। शाङ्करभाष्यस्य एव अर्थम् अधुना वयं चिन्तनं कृतवन्तः। तस्मात् 12 श्लोकतः आरभ्य अग्रिमवर्गे पश्यामः इति उक्त्वा अद्यतनवर्गम् अत्र समापयामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। सर्वेषां प्रणामः। धन्यवादः। धन्यवादाः।